सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। चक्रवर्तिनः मनोः शतरूपायाः च पुत्री देवहूतिः। सा अनुपमसुन्दरी, सौम्यस्वभावा, सकलविद्यापारङ्गता च। एतादृश्याः कृते योग्यः वरः क्व प्राप्येत इति मातापित्रोः चिन्ता। सामान्याय कस्मैचित् वराय पुत्रीं दातुं न इच्छतः तौ। कदाचित् तौ स्वसमस्यां नारदं निवेदितवन्तौ। नारदः क्षणकालं विचिन्त्य अवदत्, एतस्याः कृते योग्यः वरः कश्चन अस्ति, तस्य नाम कर्दमः इति। महर्षिः सः ज्ञानी, जनप्रियः, ब्रह्मसाक्षात्कारं प्राप्तवान् च, किन्तु सः भवतोः पुत्र्याः परिणयम् अङ्गीकुर्यात् वा न इति तु न ज्ञायते इति। नारदस्य कथनं पुरस्कृत्य मनुः शतरूपा च पुत्र्याः देवहूत्याः सह कर्दममहर्षेः आश्रमं स्वयं गतवन्तौ। एतेषाम् आगमनोद्देश्यं च ज्ञात्वा कर्दममहर्षिः अचिन्तयत्, देवहूत्याः रूपज्ञानादयः सर्वत्र ख्याताः, किन्तु स्वभावः कीदृशः इति न ज्ञायते, स तु परीक्ष्या ज्ञातव्यः इति। मनुः शतरूपा देवहूतिः च आश्रमम् आगताः। कर्दमऋषिः 3 आसनानि आनीय स्थापयित्वा कृपया उपविश्यताम् इति निवेदितवान्। मनुः शतरूपा च आसने उपविष्टवन्तौ। देवहूतिः अचिन्तयत्, मम मातापितरौ वयसा ज्येष्ठौ, तयोः उपवेशनं शिष्टाचारसम्मतम् एव, किन्तु ज्ञानेन तपसा वयसा च ज्येष्ठे महर्षौ कर्दमवर्ये तिष्ठति सति मम उपवेशनम् अविनयद्योतकं स्यात्। किन्तु उपविश्यताम् इति उक्त्वा दत्तस्य आसनस्य तिरस्कारः अविधेयतायै भवेत् इति। ततः सा आसनस्य पार्श्वे भूमौ उपविश्य आसनम् अस्पृशत्। भूमौ उपवेशनात् तया विनयः द्योतितः, आसनस्य स्पर्शात् विधेयता अपि दर्शिता। एतस्मात् सन्तुष्टः कर्दममहर्षिः तस्याः स्वभावोत्कृष्टताम् अवगतवान्। रूपज्ञानादयः तु तस्याः आसन् एव, अतः मनोः प्रस्तावं सः सहर्षम् अङ्गीकृतवान्। अचिरात् एव देवहूति कर्दमयोः विवाहः यथाविधि सम्पन्नः।